श्रीकृष्णाष्टकस्तोत्रम्। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः। नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यम्। वरहावतं वधरसुन्दरवानरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः। नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यम्। वरहावतं वधरसुन्दरवानरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं
नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यम्। वरहावतं वधरसुन्दरवानरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यम्। वरहावतं वधरसुन्दरवानरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं
नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यम्। वरहावतं वधरसुन्दरवानरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यम्। वरहावतं वधरसुन्दरवानरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं
नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यम्। वरहावतं वधरसुन्दरवानरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यम्। वरहावतं वधरसुन्दरवानरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं
नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यम्। वरहावतं वधरसुन्दरवानरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रं च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यम्। वरहावतं वधरसुन्दरवानरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रं च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं
नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यम्। वरहावतं वधरसुन्दरवालरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यम्। वरहावतं वधरसुन्दरवालरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं
नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यं। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यं। वरहावतं वधरसुन्दरवालरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधर श्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रं च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यं। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यं। वरहावतं वधरसुन्दरवालरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधर श्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रं च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं
नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यं। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यं। वरहावतं वधरसुन्दरवालरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रं च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यं। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यं। वरहावतं वधरसुन्दरवालरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रं च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं
नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यं। किरीटिनं कुण्डलिनं वनमालाविभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यं। वरहावतं वधरसुन्दरवालरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यं। किरीटिनं कुण्डलिनं वनमालाविभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यं। वरहावतं वधरसुन्दरवालरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं
नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यं। वरहावतं वधरसुन्दरवानरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं नमामि कृष्णं सततं सुपूज्यं। नमोऽस्तु कृष्णाय सहाग्रजाय देव्यै च तस्यै वृषभानुजायै। नमोऽस्तु वृषण्यन्धकसात्वतेभ्यः नमो नमस्ते यदुवंशजेभ्यः। श्रीसच्चिदानन्दसुश्यामलाय राधादिगोपीजनसेविताय वृन्दावने रासविहारकाय नमो नमस्ते यदुनन्दनाय। श्रीकृष्णघनश्यामलशोभिताय दिव्याय प्रेमरससारसुशान्तिदाय आनन्दसागरसुशोभितमुक्तिदाय कृष्णाय शक्तिसहिताय नमामि नित्यम्। आनन्दसिन्धुनिजधामनिवासकाय स्वलोकवासी जनशान्ति सदा प्रदाय गोलोकमेव सततं समलङ्कृताय कृष्णाय शक्तिसहिताय नमामि नित्यम्। किरीटिनं कुण्डलिनं वनमाला विभूषितं निर्भयाय मुद्रया युक्तं करकञ्जा सुशोभितं प्रसन्नवदनं देवं कृष्णं वन्दे जगद्गुरुं। श्रीवासुदेवं वसुदेवपुत्रं श्रीदेवकीनन्दकृष्णचन्द्रं श्रीरच्युतं वंशीधरं मुरारिं मां रक्षकं त्वां प्रणमामि नित्यम्। वरहावतं वधरसुन्दरवानरूपं बिम्बाधरं सुमधुरं शिशुगोपवेशम् आनन्दकन्दमुरलीधरश्यामलं त्वां वृन्दावनालयमहं प्रणमामि नित्यम्। आनन्दमात्रञ्च सदैव निर्मलं पापं विनाशाय सतत्परं च तं स्वभक्तत्राणाय सदा सुलग्नकं
નમામિ કૃષ્ણં સતતં સુપૂજ્યં.